संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने यत्र और तत्र जैसे नित्य संबंधी शब्दों के बारे में जानकारी प्राप्त की। इस पाठ में पहले हम उनका अभ्यास करेंगे और बाद में नए नित्य संबंधी शब्द सीखेंगे। नमो नमः। नमो नमः। पूर्वतन पाठे यत्र तत्र इत्यनयोः विषये ज्ञातवन्तः। इदानीं पुनः तस्मिन् विषये एव किञ्चिदिव अभ्यासं कुर्मः। यथा यत्र मुख्यमार्गः भवति तत्र वाहनसम्मर्दः भवति। यत्र ग्रन्थालयः अस्ति तत्र अधिकानि पुस्तकानि भवन्ति। इदानीम् अहम् अर्धवाक्यं लिखामि, भवन्तः तस्य पूर्णं कुर्वन्तु। यत्र निर्वाचनं भवति। तत्र इदानीम् एतस्य वाक्यस्य पूरणं कुर्वन्तु। कः वदति? विनायक वदतु। यत्र यत्र निर्वाचनं भवति तत्र जनसम्मर्दः भवति। उत्तमम्। यत्र निर्वाचनं भवति तत्र आरक्षकाः भवन्ति। उत्तमम्। यत्र निर्वाचनं भवति तत्र यानानि भवन्ति। यत्र निर्वाचनं भवति तत्र अनुपङ्क्तिः भवति। यत्र निर्वाचनं भवति तत्र जनाः भवन्ति। यत्र निर्वाचनं भवति तत्र जनाः भवन्ति। यत्र निर्वाचनं भवति तत्र वाहनसञ्चारः अधिकः न भवति। उत्तमम्। यत्र निर्वाचनं भवति तत्र कोलाहलः भवति। यत्र निर्वाचनं भवति तत्र धनवितरणं भवति। यत्र निर्वाचनं भवति तत्र विद्यार्थिनः न भवन्ति। यत्र निर्वाचनं भवति तत्र वृद्धाः अपि गच्छन्ति। उत्तमम्। यत्र निर्वाचनं भवति तत्र जनाः सम्मिलन्ति। उत्तमम्। इदानीम् अन्यदेकं वाक्यं पूरयन्तु। यत्र विश्वविद्यालयः भवति तत्र यत्र विश्वविद्यालयः भवति तत्र अग्रे भवन्तः पूरयन्तु। वदतु, भवती वदतु। यत्र विश्वविद्यालयः भवति तत्र छात्राः बहु दूरात् अपि आगच्छन्ति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र महाग्रन्थालयः भवति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र उद्यानं भवति। यत्र विश्वविद्यालयः भवति तत्र उन्नत अध्ययनं भवति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र परीक्षा भवति। यत्र विश्वविद्यालयः भवति तत्र छात्रावासः भवति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र आरक्षकाः अपि भवन्ति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र विद्यार्थिनः अपि भवन्ति। यत्र विश्वविद्यालयः भवति तत्र कुलपतिः भवति। यत्र विश्वविद्यालयः भवति तत्र व्याख्यातारः भवन्ति। यत्र विश्वविद्यालयः भवति तत्र छात्रसङ्घः भवति। यत्र विश्वविद्यालयः भवति तत्र अनेकविषयाणाम् अध्ययनं भवति। उत्तमम्। यत्र विश्वविद्यालयः भवति तत्र विभिन्नप्रदेशेभ्यः छात्राः आगच्छन्ति। इदानीमेकं
नूतनम् अंशं जानीमः। कूप्याम् अधिकं जलम् अस्ति। चषके अधिकं जलं नास्ति, स्वल्पं जलम् अस्ति। कूप्यां यावत् जलम् अस्ति, चषके तावत् जलं नास्ति। यावत् जलम् अस्ति, चषके तावत् जलं नास्ति। कस्य समीपे धनम् अस्ति? विनायकस्य समीपे अस्ति वा? नास्ति। दर्शयन्तु, धनं कस्य समीपे अस्ति? वामनस्य समीपे बहु धनम् अस्ति। अजयस्य समीपे किञ्चित् धनम् अस्ति। वामनस्य समीपे यावत् धनम् अस्ति, अजयस्य समीपे तावत् धनं नास्ति। यावत् धनम् अस्ति, अजयस्य समीपे तावत् धनं नास्ति। यावत् तावत्। श्रीमद्भागवतं यावत् बृहत् अस्ति, रघुवंशं तावत् बृहत् नास्ति। श्रीमद्भागवतं यावत् बृहत् अस्ति, रघुवंशं तावत् बृहत् नास्ति। समुद्रे जलम् अस्ति, कूपे किञ्चित् जलम् अस्ति। समुद्रे यावत् जलम् अस्ति, कूपे तावत् जलं नास्ति। भारतं विशालम् अस्ति, श्रीलङ्का लघु अस्ति, विशाला नास्ति। भारतं यावत् विशालम् अस्ति, श्रीलङ्का तावत् विशालं नास्ति। भवनम् उन्नतम् अस्ति, एतद् भवनं वामनम् अस्ति। एतद् भवनं यावत् उन्नतम् अस्ति, एतद् भवनं तावत् उन्नतं नास्ति। यावत् तावत्। वयमेकम् अभ्यासं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः यावत् तावत् योजयित्वा तदेव वाक्यं पुनरुच्चारयन्तु। यथा क्रीडाङ्गणं विशालं, गृहस्य अङ्गणम् अस्ति। क्रीडाङ्गणं तावत् विशालम् अस्ति, गृहस्य अङ्गणं तावत् विशालम् अस्ति। उत्तमम्। एतस्याः गृहं बृहत्, तस्याः गृहमपि अस्ति। एतस्याः गृहं यावत् बृहत् अस्ति, तस्याः गृहं तावत् बृहत् अस्ति। बेङ्गलूरु नगरं सुन्दरं, बरेली नगरं नास्ति। बेङ्गलूरु नगरं यावत् सुन्दरम् अस्ति, बरेली नगरं तावत् सुन्दरं नास्ति। पद्यं मधुरं, गद्यं नास्ति। पद्यं यावत् मधुरम् अस्ति, गद्यं तावत् मधुरं नास्ति। सेवफलं रुचिकरं, नारङ्गफलं नास्ति। सेवफलं यावत् रुचिकरम् अस्ति, नारङ्गफलं तावत् रुचिकरं नास्ति। सः वदति, कार्यं न करोति। सः यावत् वदति, तावत् कार्यं न करोति। गीता पठति, न लिखति। गीता यावत् पठति, तावत् न लिखति। रमा लिखति, स्मरति अपि। रमा यावत् लिखति, तावत् स्मरति अपि। बकासुरः खादति, एषः न खादति। बकासुरः यावत् खादति, एषः तावत् न खादति। कर्णः
दानं करोति, विनायकः दानं न करोति। कर्णः यावत् दानं करोति, विनायकः तावत् दानं न करोति। उत्तमम्। यावत् तावत्। यावत और तावत ये दोनों भी नित्य संबंधी शब्द हैं। इनका उपयोग जितना और उतना की तरह किया जाता है। यावत् तावत्। इदानीं भवन्तः यावत् तावत् योजयित्वा वाक्यानि रचयन्तु। भवती वदतु। भवती यावत् संस्कृतं जानाति, अहं तावत् न जानामि। उत्तमम्। यावत् आम्रफलं रुचिकरं तावत् रुचिकरं तावत् नारिकेलफलं रुचिकरं नास्ति। पुनः वदतु। यावत् आम्रफलं रुचिकरम् अस्ति तावत् कदलीफलं रुचिकरं नास्ति। उत्तमम्। मन्त्री यावत् वदति तावत् कार्यं न करोति। उत्तमम्। जनाः यावत् कार्यं करोति कुर्वन्ति। पुनः वदतु। जनाः यावत् कार्यं कुर्वन्ति तावत् फलं प्राप्नुवन्ति। उत्तमम्। वयं यावत् पठामः तावत् स्मरामः। कृषिकः यावत् कार्यं करोति तावत् फलं न प्राप्नोति। कृषिकः यावत् कार्यं करोति तावत् फलं न प्राप्नोति। अहं यावत् इच्छामि तावत् कार्यं करोमि। यावत् क्रीडामि तावत् न पठामि। उत्तमम्। मम विद्यालये क्रीडाङ्गणं यावत् विशालम् अस्ति तावत् सुन्दरं नास्ति। उत्तमम्। भवान् वदतु। अहं यावत् भाषणं करोमि तावत् अन्यः न करोति। फनसफलं यावत् बृहत् अस्ति जम्बूफलं तावत् बृहत् नास्ति। जम्बूफलं तावत् बृहत् नास्ति। गौरीशङ्करशिखरं यावत् उन्नतमस्ति मेरुशिखरं तावत् उन्नतं नास्ति। उत्तमम्। रामः यावत् युद्धं करोति रावणः तावत् युद्धं न करोति। उत्तमम्। कृपणः यावत् धनं सम्पादयते तावत् दानं न करोति। गजः यावत् बृहत् अस्ति अजः तावत् बृहत् नास्ति। गजस्य शरीरं। पुनः वदतु। गजस्य शरीरं यावत् बृहत् अस्ति अजस्य शरीरं तावत् बृहत् नास्ति। वित्तकोशे यावत् धनम् अस्ति मम कोशे तावत् धनं नास्ति। उत्तमम्। एषः यावत् कार्यं करोति तावत् अहं कार्यं न करोमि। उत्तमम्। एषः यावत् असत्यं वदति अहं तावत् असत्यं न वदति। उच्चैः वदतु। एषः यावत् असत्यं वदति तावत् अहम् असत्यं न वदामि। उत्तमम्। यावत् तावत् एतयोः एवमपि प्रयोगः दृश्यते। शिशुः यावत् न पृच्छति माता तावत् क्षीरं न ददाति। इत्युक्ते शिशुः यावत् पर्यन्तं न पृच्छति तावत् पर्यन्तं माता क्षीरं न ददाति। भवती यावत् न पृच्छति तावत् अहं न वदामि। इत्युक्ते भवती यावत् पर्यन्तं न पृच्छति तावत् पर्यन्तम् अहं न वदामि इत्यर्थः। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। अहं यावत् जीवामि तावत् संस्कृतं पठामि। पुनः वदतु। अहं यावत् जीवामि तावत् संस्कृतं पठामि। उत्तमम्। अहं यावत् अस्वस्था न भवामि तावत् चिकित्सालयं न गच्छामि। उत्तमम्। यावत् बुभुक्षा न भवति तावत् भोजनं न करोमि। यावत् अध्यापिका न पाठयति तावत् अहं न पठामि। यावत् अहं संस्कृतं न जानामि तावत् अध्ययनं करोमि। उत्तमम्। इन शब्दों को जब तक और तब तक की तरह भी प्रयोग किया जा सकता है। इदानीं वयं कानिचन पद्यानि शृणुमः यत्र यावत् तावत् अनयोः प्रयोगः बहुवारं कृतः अस्ति। यावदस्ति त्रयीलोके चतुर्मुखमुखोद्भवा
यावद्वा रामचरितम् वाल्मीकि कविचित्रितम् यावदस्ति त्रयीलोके चतुर्मुखमुखोद्भवा यावद्वा रामचरितम् वाल्मीकि कविचित्रितम् क्षरन्त्यमृतधारा वा यावद्व्यासस्य सूक्तयः वाग्देव्या वरपुत्रस्य कालिदासस्य वागिरः क्षरन्ति अमृतधारा वा यावद्व्यासस्य सूक्तयः वाग्देव्या वरपुत्रस्य कालिदासस्य वागिरः तावदेषा देवभाषा देवी स्थास्यति भूतले यावच्च वंशोऽस्त्यार्याणाम् तावदेषा ध्रुवं ध्रुवा तावदेषा देवभाषा देवी स्थास्यति भूतले यावच्च वंशोऽस्त्यार्याणाम् तावदेषा ध्रुवं ध्रुवा तावदेषा ध्रुवं ध्रुवा तावदेषा ध्रुवं ध्रुवा। इदानीं यानि पद्यानि अस्माभिः श्रुतानि तेषां तात्पर्यम् एवमस्ति। संस्कृतभाषा कियत्पर्यन्तं स्थास्यति इत्येतम् अंशम् अत्र वर्णितवन्तः। ब्रह्मणः मुखात् उद्भूताः वेदाः यावत्पर्यन्तं स्थास्यन्ति तावत्पर्यन्तम् एषा भाषा स्थास्यति। आदिकविना वाल्मीकिना विरचितं श्रीमद् रामायणं यावत्पर्यन्तं स्थास्यति तावत्पर्यन्तम् एषा भाषा स्थास्यति। भगवतः व्यासस्य सूक्तयः यावत्पर्यन्तम् अमृतं वर्षन्ति तावत्पर्यन्तम् एषा भाषा स्थास्यति। वाग्देव्याः वरपुत्रस्य कविकुलगुरोः कालिदासस्य वचनानि यावत्पर्यन्तं स्थास्यन्ति तावत्पर्यन्तम् एषा भाषा तिष्ठति। तथैव आर्याणां वंशः यावत्पर्यन्तं स्थास्यति तावत्पर्यन्तम् एषा भाषा तिष्ठति। एवं यावत् तावत् अनयोः प्रयोगः बहुवारं कृतः अस्ति। मम देशः भारतम्। भवतः देशः कः? ममापि देशः भारतम्। भवत्याः देशः कः? मम देशः अपि भारतम्। भवत्याः देशः कः? मम देशः अपि भारतम्। उत्तमम्। मम देशः भारतम्। अस्माकं देशः भारतम्। अस्माकं देशः भारतम्। अस्माकं राष्ट्रपतिः अब्दुल कलामः। अस्माकं प्रधानमन्त्री अटल बिहारी वाजपेयी। अस्माकं राष्ट्रपक्षी मयूरः। अस्माकं देशस्य राजधानी देहली। अस्माकं अस्माकम्। इदानीम् अस्माकम् इति उपयुज्य
उपयुज्य भवन्तः वाक्यानि वदन्तु। दीपावली अस्माकं राष्ट्रीय उत्सवः। उत्तमम्। अस्माकं देशः सुन्दरदेशः। अस्माकं राष्ट्रपशुः व्याघ्रः। अस्माकं संस्कृतिः उत्तमा। आप मम शब्द का अर्थ और प्रयोग तो जानते ही हैं। इसी का बहुवचन है अस्माकम, जिसका अर्थ है हमारा। अब आप एक दृश्य देखेंगे जिसके गीत में अस्माकम शब्द का प्रयोग किया गया है। देशो भारतं मम भाषा संस्कृतं मम देशो भारतं मम भाषा संस्कृतं जन्मभूमिरस्माकं भारतं भारतं जन्मभूमिरस्माकं भारतं भारतं जननीयो वाङ्मयस्य संस्कृतं संस्कृतम् अनाद्यनन्द विश्वविदित शौर्य धैर्य कीर्ति कलित भारतीयावयं भारतीयावयं भारतीयावयम् अनाद्यनन्द विश्वविदित शौर्य धैर्य कीर्ति कलित भारतीयावयं भारतीयावयं भारतीयावयम्। अहमिदानीम् एकां कथां कथयामि। चित्रदुर्गं नाम नगरं। तत्र गुणाकरः इति शिल्पकारः आसीत्। सः शिल्पकलायाम् अतीव निपुणः आसीत्। तस्य शिल्पकौशलम् अनन्यसाधारणम् आसीत्। मनुष्यस्य मूल आकृतिः यथा अस्ति तथैव सः प्रतिमां निर्माति स्म। अतः दूरदेशात् अपि जनाः आगच्छन्ति स्म। आत्मनः शिल्पाकृतिं कारयित्वा भूरि धनं यच्छन्ति स्म। एकदा गुणाकरः तस्य नगरस्य ज्योतिषिकस्य गृहं गतवान्। सः स्वस्य जन्मपत्रिकां दर्शयित्वा पृष्टवान् च, किं मम दीर्घायुष्यम् अस्ति इति। ज्योतिषिकः तस्य जन्मपत्रिकां सूक्ष्मतया परिशीलितवान्। उक्तवान् च, भोः, भवतः आगामी शुक्रवासरः प्राणघातकः अस्ति, भवतः मृत्युयोगः अस्ति इति उक्तवान्। तदा गुणाकरः तं पृष्टवान्, भोः, किं कृतं चेत् मृत्युयोगः अपसरेत्? कमपि उपायं वदतु भोः इति। तदा ज्योतिषिकः उक्तवान्, भोः, आगामी शुक्रवासरः प्राणघातकः अस्ति, तदुत्तरशुक्रवासरः इतोपि भयङ्करः, किमपि कर्तुमेव न शक्यते इति उक्तवान्। तदा गुणाकरः तत् श्रुत्वा हतोत्साहः जातः, भूमौ पतितवान्। कथमपि ततः उत्थाय सः ज्योतिषिकं पृष्टवान्, किं कृतं चेत् अहम् एतस्मात् मुक्तः भवामि? किमपि वदतु भोः इति उक्तवान्। तदा ज्योतिषिकः किञ्चित् चिन्तनं कृत्वा उक्तवान्, एकम् उपायं वदामि, तथैव भवान् अनुसरतु। भवान् शिल्पकलायाम् अतीव निपुणः अस्ति, कथमपि 7 प्रतिमाः उत्तमतया भवान् निर्मातु, अनन्तरं
तन्मध्ये भवानपि तिष्ठतु। यदा यमदूतः आगच्छति अष्टप्रतिमाः समानाः पश्यति, भ्रान्तः भूत्वा भवन्तम् अभिज्ञातुं न शक्नोति, पुनः प्रतिगमिष्यति। ततः भवतः मृत्युयोगः अपसरेत् इति। तदा गुणाकरः तस्य वचनं श्रुत्वा तथैव कृतवान्। सप्तप्रतिमाः निर्मितवान्, तन्मध्ये स्वयमपि स्थितवान्। अनन्तर शुक्रवासरे यमदूतः आगतवान्। सः अष्टप्रतिमाः सम्यक् परिशीलितवान्, किन्तु गुणाकरम् अभिज्ञातुम् अशक्तः सन् सः प्रतिगतवान्। यमः एतद्दृष्ट्वा कुपितः सन् उक्तवान्, भोः, आगामि शुक्रवासरे पुनः गच्छतु, तस्य प्राणान् आनयतु, अन्यथा भवन्तमेव दण्डयामि इति। तदा यमदूतः स्वस्य समस्यां निवेदितवान्। तदा यमः कञ्चन उपायं सूचितवान्। सः यमदूतः शुक्रवासरे पुनरपि गुणाकरस्य गृहं गतवान्। गुणाकरः अद्यापि सप्तप्रतिमानां मध्ये स्थितवान् आसीत्। यमदूतः तासां पुरतः स्थित्वा प्रतिमानां श्लाघनं कुर्वन् उक्तवान्, अहो, एतासां प्रतिमानां निर्माता कः स्यात्? तस्य नैपुण्यम् अद्भुतमेव इति। तत् वाक्यं श्रुत्वा मध्ये स्थितः गुणाकरः हर्षेण सः आत्मानमेव विस्मृतवान्। अनुक्षणं सः अहमेव एतासां प्रतिमानां निर्माता इति उक्तवान्। झटिति यमदूतः गुणाकरम् अभिज्ञातवान्, पाशेन बद्ध्वा तं यमलोकं नीतवान् च। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ ये पाठ अब समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।